सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। अद्य तावत् संस्कृतसप्ताहस्य उद्घाटनसमारोहः परिपाल्यते। तत्र च विषयरूपेण निर्धारितं विद्यते अद्यतनं विश्वं संस्कृतं च। इदं विषयम् आलम्ब्य किमपि प्रतिपाद्यते। तत्र प्रथमं तावत् इदं विचारणीयं भवति अद्यतनस्य विश्वस्य किं महत्त्वमस्ति। अद्यतनं विश्वं कस्यां परिस्थितौ पुरातनाद् विश्वात् भिन्नं भवति। पुनश्च अद्यतनस्य विश्वस्य किं वैशिष्ट्यमस्ति। तत्र अद्यतनस्य विश्वस्य तावत् विद्यते किमपि अपूर्वं वैशिष्ट्यं। तत्र तावत् अद्यतने विश्वे टेक्नोलॉजी इति यदुच्यते तस्य यथा विकासः संजातः अस्ति तादृशः विकासः प्रथमं नासीत्। इदानीं सर्वोऽपि लोकः कुत्रचिदपि अवस्थितः अन्यत्र अवस्थितेभ्यः जनेभ्यः वार्तालापं करोति। पुनश्च स्वल्पेनैव कालेन देहलीतः न्यूयार्क नगरं प्रत्यपि गमनं भवितुमर्हति, किं वा देहलीतः बीजिंग नगरं प्रत्यपि गमनं भवितुमर्हति। तथा च यथा विज्ञानस्य प्रौद्योगिक्याश्च विकासः संजातः अस्ति सोऽयं विकासः अद्यतनं विश्वं निर्माति। यथा यदा अस्माभिः अध्ययनं कृतं तस्मिन् काले एतादृशः विकासः नासीत्। इतः प्राक् केवलं 30 वर्षात् प्रागेव एतादृश्यः सुविधाः नैव आसन्। गमनागमनस्य एतादृशी व्यवस्था नासीत्। लोकः सर्वोऽपि यदि कुत्रचित् गन्तुमिच्छति चेत् तत्र गमनाय किमपि अन्यत् करणीयं अपेक्षितमासीत्, यानम् अपेक्षितमासीत्, समयः अधिकतरः अपेक्षितः अभविष्यत्। परन्तु इदानीं तावत् किं भवति, अत्यन्तं स्वल्पेनैव कालेन वयं सुदूरं विश्वं प्रति गन्तुं पारयामः। चीनदेशं वा भवतु, चीनदेशं प्रति वा गमनं भवतु, अमेरिकादेशं प्रति वा गमनं भवतु, किं वा अन्यत्रापि गमनं यद्भवतु, तत्र वयं गच्छामः। अनेन किं सञ्जातं, विकासः तीव्रतरः सञ्जातः। कीदृशोऽयं विकासः? अयं विकासः भौतिकः विकासः। अयं भौतिको विकासः अत्यन्तं तीव्रतरः सञ्जातः। परन्तु जनानां वैचारिकी परिस्थितिस्तथा नास्ति। तेषां विकासस्तथा नैव सञ्जातः। इदानीमेव अस्माभिः श्रूयते अफगानिस्तान प्रान्ते देशे तालिबान जनैः
शासनम् अधिकृतमस्ति। तत्र च यद् राज्यमासीत् प्राथमिकं तद् राज्यं सर्वथा अधिगृहीतं तालिबान् जनैः। ते च कया रीत्या कार्यं करिष्यन्ति कुर्वन्ति एतत्तु अस्माभिः सर्वैरपि ज्ञातमस्ति। इतः प्रागपि 20 वर्षात् प्राक् तालिबान् द्वारा यदा अफगानिस्तान देशस्य उपरि शासनं क्रियमाणमासीत् तत् शासनं परावृतम् आसीत्, पराहतम् आसीत् अमेरिका देशीय शासने। तत्र च महत् साहाय्यम् आचरितम्। ततः प्रागपि तत्र अफगानिस्तान मध्ये तालिबान वासिनां जनानां शासनमासीत्। पुनश्च इदानीमपि तेषामेव शासनं सन्ति। सीरिया प्रान्ते तादृशी एव समस्या दृश्यते। केषुचित् टर्की इति देशे, अन्यत्रापि केषुचित् देशेषु तथैव तादृशी एव समस्या दरीदृश्यते। हटिंगटन महोदयैः स्वकीये पुस्तके क्लैश ऑफ सिविलाइजेशन इति नामके एवं चर्चा कृता यत् आगामिनि काले ईसाई धर्मानुयायिनां, ईसाई संप्रदायानुयायिनां, इस्लाम संप्रदायानुयायिनां च संघर्षः भविष्यति इति तेन स्वकीये ग्रन्थे प्रतिपादितम्। सोऽयं ग्रन्थः इदानीं प्रायशः 30 वर्षदेशीयः सञ्जातः। तस्य च फलमपि दृश्यते। यतोहि अमेरिका देशे तथा आक्रमणं कृतमपि आसीत्, यदर्थं तत्र ओसामा बिन लादेन नामकस्य आतंकवादिनः हत्यार्थम् अमेरिका देशेन महान् प्रयत्नः समाचरितः। परन्तु इदानीमपि किं सञ्जातम्? 20 वर्षं यावत् अमेरिका देशेन तत्र स्थितम् आसीत्। परन्तु यदैव अमेरिका देशस्य सैनिकाः ततः गन्तुम् आरब्धवन्तः तदानीमेव अत्यन्तमेव शीघ्रं तत्र पुनरपि तालिबान् जनानां शासनं सञ्जातम्। तर्हि पश्यतु, अद्यतनीयं विश्वं विचित्रमस्ति। भौतिकी समृद्धिः विद्यते, भौतिको विकासः विद्यते, परन्तु अपरथा किमस्ति? अपरथा तत्र विचारस्य तादृशः विकासः नास्ति। कुतो नास्ति तादृशः विकासः? तत्रापि इदं कारणमस्ति। यतोहि ते तावत् जनाः केवलं स्वकीयमेव संप्रदायम् उत्तमं चिन्तयन्ति। अन्यः कश्चन यः संप्रदायः अस्ति, सः संप्रदायः सर्वोऽपि मिथ्या विद्यते इति तेषां विद्यते सिद्धान्तः। यतोहि तत्र एवमपि प्रोच्यते, यः कश्चन काफिर भवति सः दण्डनीयः।
यह कश्चन मद ग्रंथानुसारम न चलति सह दंडनीयः। पश्चिम दर्शनस्य विकासं ये पठितवन्तः ये जानन्ति तैरिदं ज्ञायते सम्यक्तया यत् प्रायशः 1,000 वर्षं यावत् पाश्चात्य दर्शन परंपरायाम् एकस्तावद् अंधकारयुगः आसीत्। तस्मिन् अंधकारयुगे यस्तावद् अंधकारयुगः आसीत् तस्मिन् अंधकारयुगे यः कश्चित् स्वकीयं नवीनं सिद्धान्तं प्रतिपादयितुम् इच्छति स्म सः दण्डितः अभवत्, दण्डितो अभवत्। यस्तावत् किमपि विपरीतं यः धर्मः तत्र प्रसिद्धिमासीत् तस्य धर्मस्य सिद्धान्तानां विरोधेन यदि कश्चन किमपि वक्तुम् आरभते स्म तदा सः दण्डितः अभवत् सर्वथा। अतएव तादृशी या स्थितिः सा स्थितिः कदाचित् परिवर्तिता पाश्चात्य परंपरायां दर्शनस्य प्रभावे। इदानीं तावत् एका प्रक्रिया प्रचलति यस्यां प्रक्रियायां तथा विकासः नास्ति परन्तु आग्रहः तादृगेव विद्यते। अतएव यदा हटिंगटन महोदयः क्लैश ऑफ सिविलाइजेशन इति वदति सभ्यतयोः संघर्षो भविष्यति इति यदा सः वदति तदा तस्य अयमेव अभिप्रायः यत् एका सभ्यता पाश्चात्य सभ्यता विद्यते, अपरा सभ्यता इस्लाम धर्मानुयायिनी सभ्यता विद्यते। तयोः सभ्यतयोः संघर्षः भविष्यति इति तस्य उद्घोषः आसीत्। तादृशश्च उद्घोषः इदानीं सत्यतया प्रतिफलति इव प्रतीयते। यतो हि तत्र वर्ल्ड ट्रेड सेंटर मध्ये आक्रमणम् आसीत्, इदानीन्तनः दीर्घः संघर्षः आसीत्। तत्र कीदृशः संघर्षः पश्यतु। प्रथमम् इराक देशेन सह, अनन्तरम् इदानीम् अफगानिस्तान देशेन सह, पुनश्च अन्यत्रापि देशेषु एषः संघर्षः प्रचलति। परन्तु तेषु संघर्षेषु किमपि नैव लभ्यते, सारतया न लभ्यते। कुतः सारतया न लभ्यते? तत्र कारणमिदं यतो हि एकः धर्मः, एकः धार्मिकः संप्रदायः सत्यतया स्वीकृतः, यत् तत्र प्रतिपादितमस्ति तदेव सत्यम्। पश्चिम दर्शन परंपरायां एषस्तु दीर्घकालीनः संघर्षः। सोऽयं संघर्षः अवगन्तुं शक्यः यतो हि यस्य मया उदाहरणं प्रतिपादितमासीत्। प्रथमम् एषा धारणा आसीत्, एषस्तावदाग्रहः आसीत् यत् यः कश्चन एकं विशिष्टं धर्मम् अनुपालयति, एकस्य विशिष्टस्य संप्रदायम् एकं विशिष्टं धार्मिकं संप्रदायम् अनुगच्छति, तस्य सिद्धान्तान् परिपालयति, सः एव स्वीकर्तव्यः। यतो हि तस्य धर्मस्य सिद्धान्तेषु, धर्मग्रन्थेषु ये सिद्धान्ताः प्रतिपादिताः सन्ति ते सिद्धान्ताः एव सत्याः सिद्धान्ताः सन्ति।
तेषां सिद्धान्तानां परिपालनम् आवश्यकमस्ति। अतएव यदि कश्चन तेषां सिद्धान्तानां विरोधं करोति, तान् सिद्धान्तान् विरुणद्धि, तर्हि सः दण्डनीयः भविष्यति। यदा पाश्चात्य दर्शन परंपरायां कांट नामकः विद्वान् संजातः, तेन इदं व्यवस्थापितं यत् वस्तुतः यद् ज्ञानं भवति तस् ज्ञानं केवलं विज्ञानेनैव लभ्यते। धार्मिक ग्रन्थैः ज्ञानं नैव प्रदीयते। तत्र यदपि अस्ति तत्सर्वम् आस्थायाः विषयः। तदुच्यते critic of pure reason and the critic of practical reason। यत्तावत् critic of pure reason नामके ग्रन्थे लिखितमस्ति, तत्र तावत् शुद्ध बुद्धि, सा तावत् वस्तुतः शुद्ध बुद्धि मीमांसा भवति। किं तावत् शुद्धया बुद्ध्या किं तावत् गृहीतुं शक्यते, किं तावत् निर्धारयितुं शक्यते। तत्र ईश्वरः नैव निर्धारयितुं शक्यते। यदपि निर्धारयितुं शक्यते तत्सर्वमपि वस्तुतः साइंटिफिक भवति, वैज्ञानिकं भवति। अन्यत् सर्वम् अवैज्ञानिकं भवति। अवैज्ञानिकं भवति नाम किं? तत् सत्यतया स्वीकर्तव्यं न वा? तत्र एकं एवं तावत् तत्र निर्धार्यते यद् वस्तुतः यत् किञ्चिदपि तेन भिन्नम् अस्ति तत् सर्वमपि सम्यक् नास्ति, असम्यक् भवति। असम्यक् भवति नाम तस्य विषये किमपि निर्धारणं नैव कर्तुं शक्यते। तर्हि तत्सर्वमपि आस्थायाः विषयः, सः सर्वोऽपि आस्थायाः विषयः। स्वीकर्तव्यः न वा स्वीकर्तव्यः इति विषये किमपि न वक्तुं शक्यते। यतोहि सर्वथा सर्वेपि तथा एवं पश्यतु, एकः सिद्धान्तः आसीत्, एकः आग्रहः आसीत् यत् एक एव धर्मः सत्यः, एक एव धार्मिक संप्रदायः सत्यः भवति, अन्ये सर्वेपि धार्मिक संप्रदायाः असत्याः सन्ति इति एकः आग्रहः। विज्ञानेन तावत् एवं प्रतिपादितं सर्वेपि धार्मिक संप्रदायाः असत्याः सन्ति। यदि मनुष्यः मुक्तिं काङ्क्षति तर्हि सर्वेपि धर्माः परित्यक्तव्याः, सर्वेपि धार्मिक संप्रदायाः परित्यक्तव्याः इति रीत्या एकः सिद्धान्तः वैज्ञानिक विचार पद्धत्या समः। परन्तु तत्र तावत् विचित्रा स्थितिर्विद्यते। एवं सत्यपि धार्मिक जनाः बहवः सन्ति संसारे। तेषां धार्मिक जनानाम् आग्रहाः अपि सन्ति। तत्र कारणमिदम्, एवं यदपि भवति तदापि केचन धार्मिकाः भवन्ति, केचन तावत् वैज्ञानिकाः सन्तोपि धार्मिकाः भवन्ति। इदमपि दृश्यते। यतो हि वस्तुतः यदि ईश्वरस्य विषये प्रश्नः स्यात् तर्हि विज्ञानं तावत् नेदं साधयितुम् अर्हति यत् ईश्वरः अस्ति, पुनश्च नेदमपि साधयितुम् अर्हति ईश्वरः नास्ति। पुनश्च विज्ञानं तावत् नेदं साधयितुं समर्थं यत् किमपि कर्म यद् भवति तस्य कर्मणः किमपि फलं भवति न वा।
अर्थात जन्मनः अनन्तरं कस्यचिदपि कर्मणः किमपि फलं भवति न वा भवति एतद् विज्ञानेन कदाचिदपि साधयितुं न शक्यते। यतोहि तत्सर्वं विज्ञानस्य परिधौ नैव समायाति। तर्हि एते सर्वेपि सिद्धान्तः यदि कश्चन एवं विश्वसिति यत् यत् कर्म क्रियते तस्य कर्मणः किमपि फलं भवति जीवनानन्तरं, यः कश्चन एवं विश्वसिति यत् तस्य कर्मणः किमपि फलं न भवति जीवनानन्तरं, तदिदम् उभयमपि दर्शनम्। एतद्द्वयमपि दर्शनं भवति। द्वयोरपि दर्शनयोः समर्थकं विज्ञानं न भवति। यतोहि विज्ञानम् एतयोः पक्षयोः कस्यचिदपि पक्षस्य समर्थकं न भवति। परन्तु किं सञ्जातमस्ति, आङ्ग्लभाषायाम् एकः शब्दः समायाति साइंटिज्म। एकं भवति विज्ञानं यदुच्यते साइंस, एकं भवति साइंटिज्म। अस्यायम् अभिप्रायः भवति यदपि किञ्चित् विज्ञानान्तरभूतमस्ति तत्तु विज्ञानान्तरभूतमस्तेव, परन्तु सर्वमपि वैज्ञानिकदिशा एव दृष्टं यत्किञ्चिदपि विद्यते संसारे। परन्तु समस्या एषा भवति, एषः आग्रहः भवति तेषां ये तावत् वैज्ञानिक दृष्टिम् अनुपतन्ति, वैज्ञानिक दृष्टि पक्षपातिनो ये भवन्ति, तत्पक्षपातेन सर्वमपि ये स्वकीयया पद्धत्या एव स्वीकर्तुम् इच्छन्ति। अन्ये तावत् भवन्ति यैः एवं स्वीक्रियते यत् विज्ञानं यद्भवतु नाम तस्य दृष्टिः अन्या, अन्यत् सर्वं यदस्ति तत्सर्वं सर्वस्मिन् विषये कश्चन ग्रन्थः यः समागतः अस्ति तेन ग्रन्थेन यत् प्रतिपादितम् अस्ति तदेव तदुपरि एव विश्वासः कर्तव्यः इति अनया रीत्या यः स्वीकारः अस्ति, तस्मात् कारणात् द्वयोः अत्यन्तिकः अहिनकुलवद्विरोधः पुरः समायाति। इदानीं यः प्रश्नः समुपस्थितः विद्यते, अधुनातनं विश्वं संस्कृतं च, तर्हि अधुनातनं विश्वम् एतादृशमस्ति। एतादृशे विश्वे संस्कृतं किं कर्तुं शक्यते इति अस्माभिः विचारणीयम्। तत्र एवम् अवगन्तव्यम्, भारतीय दर्शन परंपरायां कदाचिदपि एतादृशः अंधकारयुगः नैव समागतः। यतोहि वेदेष्वपि नासदीय सूक्ते एवं प्रोच्यते सह वेत्ति न वा अस्य जगतः कर्ता कथम इदं जगत् उत्पन्नमस्ति सः अपि जानाति न वा जानाति इत्यस्य संकेतः तत्रापि लभ्यते। पुनश्च विभिन्नाः विचारपद्धतयः सन्ति। यास्तावद् विभिन्नाः विचारपद्धतयः सन्ति तासां पद्धतीनाम् आत्यन्तिक विरोधः यद्यपि विद्यते, परन्तु आत्यन्तिक विरोधे सत्यपि परस्परम् एकस्य अपरं प्रति आग्रहः भवति, खण्डनं भवति, परित्यागः भवति, परन्तु तादृशः आग्रहः नास्ति।
यत् यदिदं मम दर्शनमस्ति, यदयं मम संप्रदायः अस्ति, स एव संप्रदायः सत्यः अस्ति। किं वा यदि अन्यः कश्चन संप्रदायः अस्ति, सः संप्रदायः असत्यः अस्ति। यद्यपि एवं वक्तुं शक्यं, यतोहि दर्शनानां पारस्परिकः विरोधः अस्ति। एकं दर्शनम् इदमेव वदति यत् मदीयमेव दर्शनं युक्तिसङ्गतमस्ति, मदीयमेव दर्शनं स्वीकर्तव्यमस्ति, अन्यत् किञ्चिदपि दर्शनं नैव स्वीकर्तव्यमस्ति। तथैव धार्मिकसम्प्रदायानामपि स्थितिः एवं तत्रापि वक्तुं शक्यं यत् केवलम् अस्माकं सम्प्रदायः यः भवति सः सम्प्रदायः एव युक्ततरः, सः सम्प्रदायः एव सम्यक्। अन्यस्तावद् यः सम्प्रदायः अस्ति सः सम्प्रदायः युक्ततरः नास्ति, सम्यक् नास्ति इति आग्रहस्तु अत्रापि विद्यते। परन्तु कुत्र अन्तरमाय? यतोहि सर्वोऽपि लोकः यत्किञ्चित् करोति तस्य सः एव कर्ता भवति, तस्य फलं स एव भुङ्क्ते। अन्यस्य कृते यत्किञ्चिदपि करोति, यथा तत्र अयं यः सिद्धान्तः अस्ति यत् अन्येपि जनाः अस्माकं मार्गे नेयाः भवन्ति, नेयाः सन्ति इति यः सिद्धान्तः तत्र विद्यते अन्येषु दर्शनेषु, अन्येषु धर्म संप्रदायेषु, तादृशः सिद्धान्तः अत्र नास्ति। नैव कुत्रचिदपि एवं तत्र स्वीकृतमस्ति, प्रतिपादितमस्ति यत् इमे लोकाः, इमे जनाः ये भ्रान्ताः सन्ति एतावत् तु पर्याप्तमस्ति। परन्तु ते भ्रान्ताः सन्तुपि बलात् नैव स्वस्मिन् मार्गे नयाः। यतोहि बलात् यदि ते स्वस्मिन् मार्गे आगताः अपि तदा तेषां कर्तृत्वं न भविष्यति, तेषां फलोपभोक्तृत्वं न भविष्यति। यतोहि कर्ता स एव भवति यस्तावत् स्वतन्त्रः, स्वतन्त्रः कर्ता इति श्रूयते। तर्हि स्वतन्त्रता अपेक्षिता, स्वातन्त्र्यम् अपेक्षितम्। तर्हि कीदृशं स्वातन्त्र्यमिदम्? इदं तावत् वैचारिकं स्वातन्त्र्यम्। निर्णयः स्वयं कर्तव्यः, निर्णयानन्तरं स्वयमेव स्वस्य मार्गस्य परिपालनं कर्तव्यम्। यदि केनचित् अन्येन प्रवृत्तः कश्चन किमपि कार्यं करोति तर्हि सः यः प्रवृत्तः सः तथा फलभाग न भवति। यतोहि स जनः प्रयोज्यः कर्ता न तु स्वतन्त्रः। यस्तावत् स्वतन्त्रः कर्ता तस्यैव फलभोक्तृत्वं, तस्यैव कर्तृत्वं। तर्हि इदं स्वातन्त्र्यं कुत्र विद्यते? विचार स्वातन्त्र्यम् अस्ति। अतएव तत्र निरुक्तग्रन्थे एकः प्रसङ्गः समायाति। तस्मिन् प्रसङ्गे एवं प्रतिपादितमस्ति यत् इदानीं ऋषयः न भविष्यन्ति तर्हि कः ऋषिर्भविष्यति? ऋषिर्नाम साक्षात् कृतधर्म यः सः ऋषिः। ऋषयो मंत्रद्रष्टारः इति श्रूयते। तर्हि यैः स्वयं दृष्टमस्ति यदि ते किमपि वदन्ति तदा स्थितिर्भिन्ना भवति। यैस्तु नैव किञ्चित् दृष्टमस्ति, यदि सः कश्चित् किमपि ब्रवीति तर्हि तस्य यत् कथनं भवति तत् कथनं तथा आदरणीयं न भवति, प्रामाणिकं न भवति। तर्हि ऋषिः कः भविष्यति? तर्हि तत्र
प्रोक्तमस्ति तर्कः ऋषिर्भविष्यति, तर्कस्तावत् ऋषिर्भविष्यति। तथा च संस्कृतस्य अनुरागिभिः, संस्कृतस्य विद्वद्भिः एतत् तावत् प्रायशः 2000 वर्षात् प्रागेव एतत् सिद्धान्तितम्, एतद् अवगतम् यत् वस्तुतः यदपि किञ्चित् स्वीकरणीयं भवति तदेव स्वीकरणीयं भवति यत् युक्तिसङ्गतमस्ति, यत् तावत् तर्कसङ्गतमस्ति। अतएव संस्कृते सर्वत्रापि विचार स्वातन्त्र्यं दृश्यते। एवं आग्रहः नास्ति यत् इदमेव यत् प्रतिपादितं तदेव स्वीकर्तव्यम्। दर्शनेषु तथा श्रूयते, धर्मेऽपि तथैव श्रूयते। केवलम् एका स्मृतिर्नास्ति, अपितु अनेकाः स्मृतयः सन्ति। याज्ञवल्क प्रणीता स्मृतिः, मनु प्रणीता स्मृतिः, शंख प्रणीता स्मृतिः, अनया रीत्या अनेकाः स्मृतयः सन्ति, अनेकानि धर्मसूत्राणि सन्ति। किमर्थं तावत्? यतो हि काले काले तथा विचार्ये तैः आचार्यैः तैः शास्त्रकृद्भिः तथा निर्धारणं। तत्र एवं कश्चन आग्रहः नास्ति यत् एक एव ग्रन्थः अस्ति। यथा एवं श्रूयते कस्यचित् ग्रन्थस्य विषये, कस्यचित् विषये पाश्चात्य तर्कशास्त्रे एकः भवति उभयतो पाशः, उभयतः पाशः। तत्र यदि एवम् अस्ति चेत् तर्हि न स्वीकर्तव्यम्, यदि एवम् अस्ति चेत् तर्हि तस्य उपयोगः नास्ति। तत्र एकस्य संप्रदाय विशेषस्य ग्रन्थस्य विषये कदाचित् एकः उभयतः पाशः प्रतिपादितः आसीत्। यत् अन्ये ग्रन्थाः इमं ग्रन्थम् अनुसरन्ति, एतद् ग्रन्था विरोधिनः, तर्हि एषः ग्रन्थस्तु विद्यते एव अन्येषां ग्रन्थानां प्रयोजनम्। यदि तावत् अन्ये ग्रन्थाः एतद् ग्रन्थ विरोधिनः, तर्हि तेषां तु प्रयोजनम् अवश्यमेव नास्ति इति रीत्या केवलस्य एकस्यैव ग्रन्थस्य प्रयोजनम् अस्ति इति रीत्या एका युक्तिः ते समुपस्थाप्यते। तत्र किमर्थम् एषा युक्तिः समुपस्थाप्यते? तत्र कारणमिदं यत् एकस्यैव ग्रन्थस्य तथा महत्त्वं प्रतिपाद्यते, तत्र च यत् किञ्चिदपि तद् भिन्नमस्ति, तद् विपरीतमस्ति, तन्नैव स्वीकर्तुं शक्यते। तर्हि अनया रीत्या यदा प्रोच्यते, यदा समस्याः समुपस्थाप्यन्ते, तदा किं मतं स्वीकर्तव्यं, किं मतं न स्वीकर्तव्यम्। इदानीं किं भवति पश्यतु। प्राचीनकाले सर्वेपि स्वस्मिन् प्रान्ते स्थिताः आसन्। गमनागमनस्य तथा सौविध्यं नासीत्। अतएव भिन्नानां संस्कृतीनां तथा परिचयः, तथा शीघ्रतया, तथा मेलनम् असंभाव्यमासीत्। इदानीं तु किं भवति? इदानीं तु सर्वोऽपि लोकः अत्यन्तं शीघ्रतया परस्परं मिलति। एकस्मिन् प्रान्ते, एकस्मिन् देशे यद्वर्जितम् अन्यस्मिन् देशे, अन्यस्मिन् पात्रे, तत्र प्रान्ते तत् स्वीकृतं प्रतीयते। पुनश्च एकस्य देशस्य ये आचाराः सन्ति, अन्यस्मिन् देशे भिन्नाः आचाराः अपि दृश्यन्ते। तर्हि अनया रीत्या विभिन्नाः पद्धतयः, विभिन्नाः संस्कृतयः अस्माकं पुरस्तात् समागताः। भिन्न भिन्न रूपेण, अत्यन्तं भिन्नतया, परस्पर विरोधेन ते समुपस्थिताः। यदि परस्पर विरोधेन समुपस्थिताः भवन्ति,
तर्हि संस्कृतीनां विषये एषा विचित्रा स्थितिः, धार्मिकसम्प्रदायानां विषये एषा विचित्रा स्थितिः। किं स्वीकर्तव्यं किं वा न स्वीकर्तव्यं, किं सत्यं किम् असत्यम् अस्ति, कया रीत्या कस्य संप्रदायस्य सत्यत्वं, कया रीत्या कस्य संप्रदायस्य असत्यत्वम्, एतत् सर्वमपि विचित्रमिव प्रतिभाति। वैज्ञानिकरीत्या तथा निर्धारणम् अशक्यं भवति। सति चैवं किं भवति, विरोधाः समुपस्थिताः। तेषु विरोधेषु समुपस्थितेषु हिंसाः जायन्ते, परस्परं दण्डाः भवन्ति, दण्डिताः भवन्ति जनाः, एवं रीत्या कार्यं प्रचलति। अतः एव संस्कृतस्य इदानीं तथा उपयोगः भवितुमर्हति। संस्कृते यथा विचित्राः विभिन्नाः परस्परं विरोधिनः सिद्धान्ताः समागच्छन्ति, तेषां वैचारिकं स्वातन्त्र्यं सर्वथा संरक्षितं भवति। तस्य इदानीम् अत्यन्तम् अपेक्षा, महती अपेक्षा। यदि तथा तत् स्वीक्रियते चेत् तर्हि इदानीमपि संस्कृतेन एषा प्रेरणा गृहीतुं शक्या। यदि सा प्रेरणा गृह्यते चेत् तदा इदानीन्तनाः बहव्यः समस्याः समाधातुं शक्याः। अतः एव इदानीन्तनं यद्विश्वमस्ति तस्मिन् विश्वे संस्कृतस्य उपयोगः कर्तुं शक्यः, करणीयः। तथा जनाः संस्कृतस्य महत्त्वं स्वीकुर्वन्तु। संस्कृतं कया रीत्या परस्परं तत्र इदं अपूर्वं वैशिष्ट्यं भवति। पश्यतु, भारतवर्षे ये संप्रदायाः सन्ति, दर्शन संप्रदायाः, धार्मिकाः संप्रदायाः, ते सर्वेपि संप्रदायाः, यतोहि चार्वाकः वस्तुतः एक कश्चन विचारकः आसीत्। विभिन्नाः दार्शनिकाः अपि चार्वाकनामानः आसन् इति स्वीकर्तुं शक्यम्। परन्तु चार्वाक इति नाम्ना कश्चन संप्रदायः आसीत् इति नैव स्वीकर्तुं शक्यते, तथा न प्रतिभाति। अतः एव तस्य ग्रन्थाः तथा संरक्षिताः न सन्ति। अस्तु वा, यथा कथञ्चिदपि भवतु। इदं तावत् विचारणीयम् यत् इमे विभिन्नाः सिद्धान्ताः, विभिन्नाः संप्रदायाः आचार विषये प्रायशः समानः भवति। तेषाम् आचार पद्धतिः अहिंसा सत्यमस्तेयः, एतेषां सर्वत्रापि साम्यं दृश्यते, सर्वत्रापि एतेषाम् उपयोगः दृश्यते। अहिंसा सर्वत्र विद्यते, सत्यं विद्यते, शौचं विद्यते, अपरिग्रहः विद्यते, सन्तोषः विद्यते। तर्हि एतत् सर्वं सर्वत्रापि विद्यमानम्। अतः एव पश्यतु, विभिन्नाः दार्शनिक संप्रदायाः परस्परम् आचार विषये तथा चर्चां न कुर्वन्ति, शास्त्रार्थं न कुर्वन्ति, अपितु ते प्रमाणमीमांसीयान् विषयान् अधिकृत्य, तत्त्वमीमांसीयान् विषयान् अधिकृत्य चर्चां कुर्वन्ति। यथा पश्यतु, नैयायिकानां बौद्धैः सह विवादः संजायते, तर्हि अत्र कश्चन विवादः नास्ति।
यत् हिंसा पुण्यकारकं कर्म भवति न वा, अत्र विवादः नास्ति। कुत्र विवादः विद्यते? विवादः तत्र विद्यते यत् आत्मनः स्वीकृतिः आवश्यकी न वा, आत्मनः स्वीकृतौ संजाताय कर्मफलस्य व्यवस्था सम्यक्तया कर्तुं शक्या अथवा आत्मनः स्वीकृतिं विनापि कर्तुं शक्या। तर्हि एतादृशः अनया रीत्या कश्चन विवादः तत्र भवितुमर्हति। परन्तु अन्यत्र तु तथा आचारमीमांसा विषये तथा विवादः नास्ति। इदानीं किं भवति? आचारमीमांसायाः विषये पुनश्च यतो हि सर्वा अपि आचारमीमांसाः याः सन्ति, सर्वा अपि असत्याः सन्ति, यतो हि ते ये तावत् वैज्ञानिक दृष्टिं स्वीकुर्वन्ति, तत्र आग्रहिणश्च भवन्ति, तेषां दिशा सर्वेपि आचार विषयकाः सिद्धान्ताः मिथ्या एव सन्ति, तेन स्वीकर्तुं शक्याः सन्ति प्रायशः। तर्हि सति चैवं कुत्र किं स्वीकर्तव्यं, कया रीत्या? पुनश्च तत्र आचार विषयकाः प्रश्नाः अपि समायान्ति, ये तावत् प्राक् प्रायशः सर्वथापि स्वीकृताः आसन्, इदानीं तादृशाः अपि प्रश्नाः समुपस्थिताः। यतो हि यादृक् आचरणं भवति, यादृक् कर्म क्रियते, यादृक् कर्म उचिततया स्वीक्रियते, तस्य विषये चर्चा। किं कर्म उचितम् अस्ति, किं कर्म अनुचितम् अस्ति? तर्हि इदानीं तावत् अद्यतनं विश्वं यदस्ति तद्विश्वं तस्मिन् विषयेपि नवीनान् प्रश्नान् समुपस्थापयति। अतएव किं कर्म उचितमस्ति, किं कर्म अनुचितमस्ति, एतस्मिन्नपि विषये नवीनाः प्रश्नाः समुपस्थिताः। तर्हि संस्कृतस्य तत्र कश्चन अपूर्वः उपयोगः कर्तुं शक्यः। यतो हि संस्कृते यत् तर्कशास्त्रमस्ति, तत् तर्कशास्त्रं पाश्चात्य तर्कशास्त्रमिव सर्वथा तत्त्वमीमांसातः पृथक् कृतं नास्ति। अतएव तत्तर्कशास्त्रम् अत्यन्तम् उपयोगी भवितुमर्हति। पुनश्च विचारस्य यादृशी पद्धतिरस्ति, सा पद्धतिरपि इदानीन्तने काले अत्यन्तं महत्वपूर्णं स्थानं प्राप्तुं शक्नोति। अतएव इदानीन्तनं यद्विश्वमस्ति, अधुनातनं यद्विश्वमस्ति, तस्मिन् विषये संस्कृतं मार्गदर्शकं भवितुमर्हति। यतो हि वैज्ञानिकम् एकं मानकं भवति, विज्ञानं यन्मानकम् अनुसरति, अपरं मानकं यद्भवति तत्तथा वैज्ञानिकं नास्ति, परन्तु तद्व्यावहारिकम् अस्ति। तद्व्यावहारिकं यन्मानकं तन्मानकं संस्कृतशास्त्रेषु यथा विचाराः सन्ति, तया रीत्या व्यवस्थापयितुं शक्यः। अतएव संस्कृतम् इदानीन्तने विश्वेपि अत्यन्तं महत्वपूर्णं स्थानं लभते। पुनश्च अत्यन्तां महत्वपूर्णां भूमिकां कर्तुं शक्नोति संस्कृतभाषा। तथा च संस्कृतस्य अध्येतारः अपि स्वयमेव विचार्य नवीनाः ये सिद्धान्ताः आगच्छन्ति, तान् सिद्धान्तान् अधीत्य
पुनश्च तत्र संस्कृतस्य कथं समुपयोगः भवितुमर्हति एतद् विचार्य अत्यन्तं योगदानं कर्तुं शक्यते। तर्हि अद्य एतदेव उक्त्वा अहं विरमामि। धन्यवादाः आचार्य ललितकुमार त्रिपाठी महोदयेभ्यः यैः समयः प्रदत्तः मह्यं, पुनश्च अन्येभ्यः आचार्येभ्यः ये तावदत्र समुपस्थिताः सन्ति, मदीयां वाणीं शृण्वन्ति, पुनश्च ये तावत् प्रतिभागिनः सन्ति तेऽपि धन्यवादाः। धन्योऽस्मि।